ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम्
उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ
त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम्
उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ
त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम्
उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्। ॐ त्र्यम्बकं यजमहे सुगन्धिं पुष्टिवर्धनाम् उर्वारुकम् इव बन्धनान् मृत्योर्मुक्षीयममृतात्।